मूकपञ्चशती मन्दस्मितशतकं 71-80। श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्प्ररोहि तव स्फीतश्वेतिमसार्वभौमसरणी प्रागल्भ्यमभ्येयुषी चन्द्रोऽयं युवराजतां कलयते चेटीधुरं चन्द्रिका शुद्धा सा च सुधाजरी सगचरीं साधर्म्यमालम्बते ज्योत्स्ना किं तनुते फलं तनुमतां औष्ण्यप्रशान्तिं विना त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षिरोचिष्णुनां सन्तापोऽपि निवार्यते नववचः यः प्राकर्यमङ्कुर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते वैमल्यं कुमुदश्रियां हिमरुचः कान्त्यैव सन्दुक्ष्यते ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्यैव सम्पद्यते स्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते कामाक्ष्याः स्मितदीधितेर्विशति मां नैसर्गिको भासते प्राकाश्यं परमेश्वरप्रणयिनीं त्वन्मन्दहासश्रियः श्रीकामाक्षी मम क्षिणोतु ममतां वैचक्षणीमक्षयां यद्भीत्येव निलीयते हिमकरः मेघोधरे शुक्तिका गर्भे मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा हेरम्बे च गुहे च हर्षभरितं वात्सल्यमङ्कुरयत् मारद्रोहिणि पूरुषे सगभुवं प्रेमाकुरं व्यञ्जयत् आनम्रेषु जनेषु पूर्णकरुणां वैदग्ध्यमुत्तालयत् कामाक्षि स्मितमञ्जसा तव कथं कारं मया कथ्यते संक्रुद्धद्विजराजकोऽप्यविरतं कुर्वन् द्विजैः सङ्गमं वाणी पद्धति दूरगोपि सततं तत्साहचर्यं वहन् अश्रान्तं पशुदुर्लभो विकलयन् पत्यौ पशूनां रतिं श्रीकामाक्षि तव स्मितामृतरसं स्यन्दोमयि स्पन्दताम् श्रीकामाक्षि महेश्वरे निरुपमं प्रेमाङ्कुरप्रक्रमं नित्यं यः प्रकटीकरोति सहजा मुन्निद्रयन् माधुरीं तद्दातृक्तव मन्दहासमहिमा मातः कथं मानितां तन्मूर्ध्नासुरनिम्नगां च कलिकाम् इन्दोषतां निन्दति ये माधुर्यविहारमण्डपभुवः ये शैत्यमुद्राकराः ये वैषद्यदशाविशेषसुभगाः ते मन्दहासाङ्कुराः कामाक्ष्याः सगजं गुणत्रयमिदं
पर्यायतः कुर्वतां वाणीगुम्बनडम्बरे च हृदये कीर्तिप्ररोहे च मे कामाक्ष्यां मृदुलस्मितांशुनिकरां दाक्षान्तके वीक्षणे मन्दाक्षग्रहीला हिमद्युति मयूखाक्षेपदीक्षाङ्कुराः दाक्ष्यं पक्ष्मलयं तु माक्षिकगुड द्राक्षाभवं वाक्षु मे सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः जात्या शीतलशीतलानि मधुराणि एतानि पूतानि ते गाङ्गानीव पयांसि देवि पटलानि अल्पस्मितज्योतिषां येन पङ्कपरम्परामलिनिताम् एकाम्रनाथप्रिये प्रज्ञानात् सुतरां मदीयधिषणां प्रक्षालयन्तु क्षणात्।